अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् देवकीनन्दनः सृष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खभृन्नन्दकी चक्री कीलकम् शार्ङ्गधन्वागदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुकैङ्कर्यरूपे सहस्रनाम जपे विनियोगः। ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाकृत्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरप्रैरदप्रैरुपरिरचितैर्मुक्तपीयूषवर्षैः आनन्देनः पुनीयादरिननिनगदा सिंहमानिर्मुकुन्दः भूः पादौ यस्य नाभिर्विगतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाशिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वस्य स्थानुर्भूतादिन्निधिरव्ययः भवो भावनो भक्ता प्रभवः प्रभुरीश्वरः शम्भुः शम्भुरादित्यः पुष्कराक्षो महास्वनः धातुरुत्तमः प्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः स्वकर्मानुस्पष्टास्थविष्टविरोध्रुवः ग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः कपिलमेयात्मा सर्वयोगविनुसृतः सर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्गविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्योहश्च राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः पुनर्वसुः उपेन्द्रो वामनः प्रांसुरमोघः शुचिरूर्जितः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः इन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः श्रीमान् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः निरुद्धः सुरानन्दो गोविन्दो गोविदां मतिः मरीचिर्दमनोऽहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः ज्योतिर्मर्षणः शास्ता विश्वात्मा सुरार्यः दुर्गरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारथिः अग्रणीर्ग्रामणी आत्मा न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः संवर्तको वह्निरनिलो धरणीधरः प्रसादः प्रसन्नात्मा विश्वसृड् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः सङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी इन्द्रो वसुदो वसुः एकरूपो बृहद्रूपः शिविविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः स्पष्टाक्षरो मन्द्रश्चन्द्रां सर्वास्करद्युतिः अमृतां सूद्भवो भानुः बिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्तान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावत्तो नैकमायो महाशनः दृश्यो व्यक्तरूपः सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः च्युतः प्रथितः प्राणः प्राणदो वासवानुजः अधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः शोकस्तारणस्तारः शूरः सौरिर्जनेश्वरः शूरश्चतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत् निरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः शूलस्य भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः क्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशनः शोभनो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्थिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः सुदर्शनः कालः परमेष्ठी परिग्रहः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थावरस्थानुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः निर्भिन्नस्थविष्ठो भूर्धर्मयूपो महामखः सत्यनेमिन्नक्षत्रे क्षमः क्षामः समीहनः ज्ञयुज्यो महेज्यष्टक्रतुः सत्रं सतां गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोचितक्रोधो स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मकृद्धर्मी सदक्षरमसक्षरम् अविज्ञाता सहस्रां सर्विधाता कृतलक्षणः हस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः करो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतबुद्धोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः यः सत्यसन्धो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महोदधिशयोऽन्तकः महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृतः महावराहो गोविन्दः सुषेणः कनकाङ्गरी योगधीरो गहनो गुप्तश्चक्रगदाधरः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वारुणो वृष्कः पुष्कराक्षो महामनाः भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः सर्वदृग्व्यासो वाचस्पतिरयो निजः साम साम निर्वाणं भेषजं भिषक् सन्न्यासः शान्तो निष्ठा शान्तिः परायणः शान्तिरस्रष्टा कुमुदः कुवलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् तत्तयाश्रयः सङ्घर्षदानन्दो नन्दिर्ज्योतिर्गणेश्वरः चितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः शीर्णः सर्वदश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः युष्मानच्युतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युन्मोमित विक्रमः शूरः शूरजनेश्वरः लोकात्मा तु लोके जनः केशवः केशिः हरिः कामदेवः कामबालः कामीकान्तः कृतागमः निर्देश्य वपुः श्रीमान् प्रमेयात्मा महादिधृत विष्णुर्वीरो जयः ब्रह्मण्यो ब्रह्म ब्रह्मा ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महायज्वा महायज्ञो महावीः सव्यस्तव प्रियस्तोत्रं सुतस्तोत्तारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेर्ता वसुप्रदः। वासुदेवो सर्वसुमनाभिः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो वीरश्रेष्ठः सन्निवाससुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दुग्धो दुःखरोधापराविदः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतारणः एकोनैकः समः किं यत्पत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी शून्यो घृताशीरतलष्टलः मानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकवान् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरासो दुरार्यः शुभाङ्गो लोकसारङ्गस्तु तन्तुस्तन्तुबद्धनः कर्मा महाकर्मा कृतकर्मा कृतागमः भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाप्रदो महाकर्तो महाभूतो महानिधिः कुन्दः कुन्दरः कुन्दः पर्जन्यः पावनो नलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः मूर्तिरणघोचिन्त्यो भयकृद्भयनाशनः निर्बृहद्वृषस्थूलो गुणभृन्निर्गुणो महान् धृतस्वधृतस्वास्य प्रावंशो वंशवर्धनः आरभृत्कथितो योगी योगीशः सर्वकामदः श्रमश्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराधिनः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुजुर्हुतभुग्विभुः विरोचनः सूर्यः सविता विरोचनः अनन्तहुतभुद्भोक्ता सुखदो नैकदोऽग्रजः निर्विन्नः सदा श्रीलोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्यजः स्वस्तिरः स्वस्तिकृत् स्वस्ति दक्षिणः रौद्रकुण्डली चक्री विक्रम्योर्जित शासनः शरवरीकरः क्रूरपेशलो दक्षो क्षमिणाम्बरः उत्तमो वीतभयः पुण्यश्रवणकीर्तनः कारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः रक्षणः सन्तो जीवनः पर्यवस्थितः नन्दरूपो नन्दश्रीर्जितमन्यः श्लोकवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्तजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः समानं प्राणनिलयः प्राणधृत्प्राणजीवनः त्वं तत्त्वविवेकात्मा जन्म मृत्युजरातिगः ऊर्ध्वस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टः क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः आङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः आङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध ॐ नमजिति वनमालीकरीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालीकरीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् इदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेः च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् अमानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान् यस्वतोत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् स प्राप्नोति विपुलं याति प्राधान्यमेव च जलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा जाति ब्रह्म सनातनम् न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयन्नैवोपजायते स्तवमधीयान श्रद्धा भक्तिसमन्वितः विद्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां। पुरुषाणां पुरुषोत्तमे। चन्द्राकनक्षत्रं खं दिशो भूर्महोदरी। वासुदेवस्य वीर्येण विधृतानि महात्मनः। सुरासुरगन्धर्वं स यक्षोरगराक्षसम्। जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्पितः। आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः। त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम्। चेत् पुरुषश्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। न ते यान्ति पराभवमों नम इति। उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम। दानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव। सोऽहमेकेन श्लोकेन स्तुत एव न संशयः। स्तुत एव न संशय ॐ नमजिति। व्यास उवाच। वासनात् वासुदेवस्य वासितं ते जगत्त्रयम्। सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ॐ नमजिति। पार्वत्युवाच। येनोपायेन लघुना विष्णोर्नाम सहस्रकम्। पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ॐ नम इति। ब्रह्मोवाच। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे। सहस्रनाम्ने पुरुषाय शाश्वते युगधर्मे नमः। सहस्रकोटियुगधारिण ॐ नम इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः। तत्र श्रीर्विजयो भूतिर्ध्रुवाणीतिर्मतिर्मम। श्रीभगवानुवाच। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते। तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां। धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः। कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः। सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायण।